इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः गणेश हेगडे। आदौ मुख्यवार्ताः। प्रधानमन्त्री श्री नरेन्द्र मोदी त्रिनिदाद टोबैगो देशे षष्ठवंशश्रेणिक भारतीय मूलस्य नागरिकाणां कृते OCI कार्ड इत्यस्य घोषणां कृतवान्। UPI इति मुद्रा विनिमय व्यवस्थायाः स्वीकरणाय कैरिबियन राष्ट्राय अभिनन्दनं च कृतवान्। अल्पसंख्यक कार्याणां मन्त्रिणा किरेन रिजिजू इत्यनेन उक्तं यत् प्रशासनेन एकसप्ताहस्य अभ्यन्तरे 26,200 हज आवेदनानां स्वीकारः आरप्स्यते। भारत ऋतुविज्ञान विभागेन आगामिषु 7 दिनेषु वायव्य मध्यभारतेषु निरन्तरं प्रचण्डवृष्टेः पूर्वानुमानं कृतं वर्तते। रष्यादेशः अफगानिस्तानदेशे तालिबान सर्वकाराय मान्यता प्रदातृवान् प्रथमः देशः अभवत्। अपि च क्रिकेट क्रीडायां बर्मिंघम नगरे एंडरसन तेंडुलकर ट्रॉफीति टेस्ट क्रीडायाः द्वितीयस्पर्धायाम् आतिथेय इंग्लैंड दलं भारतं विरुध्य क्रीडति। अथ वार्ताः विस्तारेण। प्रधानमन्त्री श्री नरेन्द्र मोदी त्रिनिदाद टोबैगो देशे षष्ठवंशश्रेणिक भारतीय मूलस्य नागरिकाणां कृते OCI कार्ड इति भारतीय विदेशी नागरिकपत्रस्य घोषणां कृतवान्, येन ते भारते प्रतिबन्धं विना निवासं कार्यं च कर्तुं शक्नुवन्ति। अद्य प्रातः त्रिनिदाद टोबैगो देशे एकं कार्यक्रमं सम्बोधयन् श्री मोदी भारतीय समुदायं स्वपैतृकभूमौ भ्रमितुं भारतेन सह सम्बन्धं गभीरं कर्तुं च प्रोत्साहितवान्। I am happy to announce that OCI cards will now be given to the 6th generation of the Indian diaspora in Trinidad and Tobago. You are not just connected by blood or surname. You are connected by belonging. India looks out to you. India welcomes you and India embraces you. श्रीमोदी UPI इति मुद्रा विनिमय व्यवस्थायाः स्वीकरणाय प्रथम कैरिबियन राष्ट्राय त्रिनिदाद टोबैगो देशाय अभिनन्दनं च कृतवान्। सः अवदत् यत् UPI अनुमोदनं न केवलं त्रिनिदाद टोबैगो देशाय अपितु भारताय अपि लाभप्रदं वर्तते। India's unified payments interface or UPI has revolutionized digital payments. Nearly 50% of the world's real-time digital transactions take place in India. I congratulate Trinidad and Tobago for being the first country in the region to adopt UPI. पञ्चराष्ट्रयात्रायाः अग्रिमपदे प्रधानमन्त्री श्री नरेन्द्र मोदी राष्ट्रपतेः जेवियर मिलेई इत्यस्य आमन्त्रणेन अर्जेंटीना देशस्य भ्रमणं करिष्यति। इयं च 57 वर्षेषु भारतीय प्रधानमन्त्रित्वेन अर्जेंटीना देशस्य प्रथमा द्विपक्षीय यात्रा भविष्यति। चर्चासु प्रचलित सहकार्यस्य समीक्षा भविष्यति। द्वयोः राष्ट्रयोः सामरिक सहभागितावर्धनस्य उपायाः च अन्वेषिताः भविष्यन्ति। आकाशवाण्या सह विशेष संवादे अर्जेंटीना देशे भारतस्य राजदूतः अजनीश कुमारः प्रधानमन्त्रिणः भ्रमणकाले चर्चायाः सम्भाव्य क्षेत्राणां रूपरेखां प्रकाशितवान्। The two leaders will try to look at prospects of strengthening our relationship in all formats, whether it is political, economic or people-to-people contacts. अल्पसंख्यक कार्याणां मन्त्रिणा किरेन रिजिजू इत्यनेन उक्तं यत् प्रशासनेन एकसप्ताहस्य अभ्यन्तरे 26,200 हज आवेदनानां स्वीकारः आरप्स्यते। अद्य नवदिल्ल्यां हज समीक्षा उपवेशनानन्तरं वार्ताहरैः सह वार्तालापं कुर्वन् श्री रिजिजूः सर्वेभ्यः आवेदकेभ्यः प्रपत्रं पूरयित्वा समयसीमायाः अभ्यन्तरे आवेदनं कर्तुम् अनुरोधं कृतवान्। सः भारतस्य हज समितिं निर्दिष्टवान् यत् समितिः समयसीमायाः पूर्वं सऊदी अरब सर्वकारस्य औपचारिकतां पूरयेदिति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते।
सममेव अयं कार्यक्रमः आकाशवाण्याः www.newsonair.gov.in वेबसाइट इत्यत्र अथ न्यूस् ऑन एआईआर मोबाइल ऐप इत्यत्र अपि उपलब्धो भविष्यति। राष्ट्रपतिपदासीनया द्रौपदी मुर्मू वर्यया अद्य नवदिल्लीनगरे डुराण्ड कप प्रतियोगिता 2025 इत्यस्य चषकानाम् अनावरणं कृतं, ध्वजं च प्रदर्शितम्। ततः परं सभां सम्बोधयता राष्ट्रपतिना उक्तं यत् क्रीडा अनुशासनस्य, दृढनिश्चयस्य, दलभावनायाः च प्रवर्धनं करोति। सा प्रोक्तवती यत् क्रीडायां जनान्, प्रदेशान्, देशान् च संयोजयितुम् अद्वितीयशक्तिः वर्तते। राष्ट्रपतिना उक्तं यत् भारते क्रीडा राष्ट्रियसमायोजनस्य एकं शक्तिशाली साधनं जातम्। भारत में खेल राष्ट्रीय एकीकरण का एक शक्तिशाली साधन रहे। जब ओलंपिक में या किसी अंतर्राष्ट्रीय प्रतियोगिता में तिरंगा लहराता है तो सभी देशवासी रोमांचित हो जाते हैं। भारत ऋतुविज्ञान विभागेन आगामिषु 7 दिनेषु वायव्य मध्यभारतेषु च निरन्तरं प्रचण्डवृष्ट्याः पूर्वानुमानं कृतं वर्तते। ऋतुविज्ञान विभागेन उक्तं यत् राजस्थानं, मध्यप्रदेशं, महाराष्ट्रम्, ओडिशा, गोवा, कर्णाटकं च समेत्य 13 राज्यानां कृते अत्यधिकवृष्टेः ऑरेंज अलर्ट इति नारङ्गवर्णसञ्चेतना प्रसारिता वर्तते। रष्यादेशेन अफगानिस्तानस्य नूतन राजदूतस्य कृते मान्यता दत्ता। अनेन सह तालिबान सर्वकाराय मान्यता प्रदातृवान् प्रथमः देशः अभवत्। एकस्मिन् वक्तव्ये रष्या विदेशमन्त्रालयेन उक्तं यत् द्वयोः देशयोः मध्ये सम्बन्धविकासस्य उत्तमाः सम्भावनाः दृष्टाः, अथ सुरक्षायाम्, आतङ्कवादविरोधे, मादकद्रव्यापराधस्य निवारणे च देशः काबुलस्य समर्थनं निरन्तरं करिष्यति। तेन उक्तं यत् विशेषतः ऊर्जा, परिवहनं, कृषिः, आधारभूतसंरचना इत्यादि क्षेत्रेषु महत्वपूर्ण व्यापार आर्थिक अवसराः अपि अत्र दृष्टाः। केन्द्रीय गृहमन्त्री अमितशाहः अद्य पुणेनगरस्य राष्ट्रिय रक्षा अकादमी परिसरस्य महान् मराठा योद्धा पेशवा बाजीराव प्रथमः इत्यस्य अश्वारूढप्रतिमायाः अनावरणं कृतवान्। अस्मिन् अवसरे प्रवदन् श्रीशाहः बाजीरावस्य अनुकरणीयं नेतृत्वं, राष्ट्रसेवा च प्रकाशयन् उक्तवान् यत् राष्ट्रिय रक्षा अकादमी भूसेनायाः, नौसेनायाः, वायुसेनायाः च भाविनेतॄणां प्रशिक्षणक्षेत्रमस्ति, यद्धि बाजीरावस्य प्रतिमायाः कृते सर्वाधिकम् उपयुक्तं स्थानं वर्तते। औपचारिकरूपेण ह्यः आरब्धः 38 दिवसीया वार्षिक श्री अमरनाथजी यात्रा दक्षिणकश्मीरस्य अनन्तनागमण्डलस्य, पहलगामस्य, मध्यकश्मीरस्य गण्डेरबलमण्डलस्य बालतालस्य मार्गद्वयादपि सुचारुतया प्रचलति। कठोरसुरक्षाप्रबन्धनेन उभयमार्गात् प्रातःकाले यात्रीणां प्रचलनम् आरब्धम्। पहलमार्गेण चन्दनवारी प्रति 3,000 भक्ताः बालताल गण्डेरबल आधारशिलशिबिरात् पवित्र गुहातीर्थं प्रति 700,700 तीर्थयात्रिकाः च अनुमताः सन्ति। हिमाचलप्रदेशे प्रावृट्टवृष्टिः निरन्तरं प्रचलति। ऋतुविज्ञान विभागेन राज्यस्य अधिकांश भागेषु जुलै मासस्य 5तः 8 दिनाङ्कपर्यन्तम् अत्यन्तं प्रचण्डवृष्टेः, वज्रपातस्य, विद्युत्पातस्य च सञ्चेतना प्रसारिता वर्तते। गृहमन्त्री अमितशाहः अद्य गुजरात, हिमाचलप्रदेश, राजस्थान, उत्तराखण्ड, छत्तीसगढ़ राज्यानां मुख्यमन्त्रिभिः सह भाषितवान्। एकस्मिन् सोशल मीडिया सन्देशे श्रीशाहः अवदत् यत् आवश्यकतावशात् जनानां कृते राज्येषु पर्याप्तसंख्यायां NDRF इति राष्ट्रिय आपदोद्धारदलानि नियोजितानि सन्ति। आवश्यकतानुसारम् इतोपि अधिकानि दलानि प्रेषयितुं शक्यन्ते। क्रिकेट क्रीडायां बर्मिंघम नगरे एज्बेस्टन क्रीडाङ्गणे एंडरसन तेंडुलकर ट्रॉफी इति टेस्ट क्रीडायाः द्वितीयस्पर्धायाः तृतीये दिने इंग्लैंड दलं भारतं विरुध्य क्रीडति इति वार्ताः।